संसदि प्रस्तुते एकविंशत्यधिकविंशशततम द्वाविंशत्यधिकविंशशततम वर्षीयार्थसंकल्पपत्रे आत्मनिर्भर भारत स्वास्थ्य कृषि क्षेत्रेषु विशेष ध्यानम्। स्वास्थ्य क्षेत्रे वृद्धिः, कोविड सूच्यौषधाय 35,000 कोटि रूप्यकाणां प्रावधानम्। प्रधानमन्त्री ग्राम कृषकाधारितं पत्रं प्रोवाच। अर्थसंकल्पपत्रे कृषि संवर्धनम् आपणं च सुदृढीकर्तुं कृषि संरचना कोशः, कृषकेभ्यः समुचित ऋण प्रदानाय तद्ऋण लक्ष्यं संवर्ध्य 50,000 कोटि रूप्यकाणि निर्धारितानि। गृहमन्त्री अमित शाह अर्थपत्रं कृषकहित साधकम् आह। अर्थसंकल्पपत्रेऽस्मिन् पूंजीगत व्यये 5.34% वृद्ध्या सह प्रधानमन्त्रिणः आत्मनिर्भर भारतं समर्थनम्। उद्योग जगत् मूलभूत विकास कारणात् स्वागतम् अकरोत्। एकीकृतापणे बृहत्तम तीव्रता। आर्थिक सत्रस्य तृतीय दिने राज्यसभायां महत्वपूर्ण विधेयक चर्चा अद्य। प्रमुख विमानपत्तन प्राधिकरण विधेयके, गर्भावस्था संशोधन विधेयके च चर्चाः। लोकसभायां राष्ट्रपत्यभिभाषण चर्चा प्रस्तावः। प्रधानमंत्री नरेंद्र मोदी इस्राएल प्रधानमन्त्रिणा बेंजामिन नेतन्याहुना समं समभाषत। असौ जनवरी मासस्य 29 दिनाङ्के नवदिल्ल्याम् इस्राएलीय दूतावासस्य समीपं दुरापादितम् आततायिकृत्यं विनिदितवान्। मोदिना नेतन्याहु समाश्वासितः यत् भारतम् इस्राएल राजनयिक परिसराणां सुरक्षाम् अभिलक्ष्य अस्ति प्रतिबद्धम्। अपि च अन्ताराष्ट्रिय वार्तासु म्यांमार देशे सोमवासरे प्रशासन परिवर्तनं कृतं। सैन्यबलेन आंग सान सूचीं समेत्य नैके शीर्षनेतारः च निगृहीताः। एकवर्षार्थम् आपत्कालः प्रवर्तितः। भारतेन प्रकाशिता चिन्ता, अपरतः अमेरिकया पुनरेकदा प्रवर्तिताः प्रतिबन्धाः। अभिवादये, अहमस्मि दिव्यानंद झा। अत्र भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विशदीकृत्य। वित्तमन्त्री निर्मला सीतारमणः सोमवासरे संसदि एकविंशत्यधिकविंशशततम द्वाविंशत्यधिकविंशशततम वर्षीयम् अर्थसंकल्पपत्रं प्रस्तुतवती, यदात्मनिर्भर भारत पत्रम् आसीत्। अस्मिन् स्वास्थ्य कृषि मूलभूत संरचनादि क्षेत्राणि विशेषतया ध्येतव्यानि सन्ति। वित्तमन्त्री स्वकीयाभिभाषणे प्रावोचत् यत् कोरोना कालस्य इदम् अर्थसंकल्पपत्रम् अर्थव्यवस्थां सुदृढीकर्तुं समुन्नेतुं च अवसरत्वेन वर्तते। तत्रैव प्रधानमन्त्री मोदी अपि एतत् भारतस्य आत्मविश्वासभावकरूपेण ख्यापितवान्। प्रस्तुतेऽस्मिन् अर्थसंकल्पपत्रे केन्द्रप्रशासनेन कृषकाणां कल्याणाय प्रतिबद्धता प्रदर्शिता। कृषकेभ्यः कृषेः न्यूनतम समर्थन मूल्यस्य सार्धैकगुणितं प्रदीयते इति संकल्पितं वित्तमन्त्रिणा। तया उक्तं यत् आपणानि सुदृढीकर्तुं कृषि संरचना कोशोऽपि उपलम्भयिष्यते। अपि च ग्रामीणावसंरचना विकासकोषाय आवंटनं 30,000 कोटि रूप्यकेभ्यः संवर्ध्य 40,000 कोटि रूप्यकाणि विधीयन्ते। प्रधानमन्त्री प्राह यत् अर्थसंकल्पपत्रे कृषि संवर्धनाय, कृषकाय संवर्धनाय च प्रबलता दृश्यते। मोदी शासनं कोरोना कालं पश्यत् स्वास्थ्य क्षेत्राय अर्थसंकल्पपत्रे अर्थवृद्धिर्विहितवत्। अनेन विशिष्टायाश्चेकस्याः परियोजनायाः प्रारम्भः विधास्यते। प्रशासनेन अर्थसंकल्पपत्र माध्यमेन आत्मनिर्भर भारत स्वास्थ्य योजनायाः लाभः देशवासिभ्यः प्रदत्तम्। स्वास्थ्यस्य आर्थिकचये 37% वृद्धिरभवत्। आत्मनिर्भर स्वस्थ भारत योजनायाः अन्तर्गतम् आगामिषु 6 वर्षेषु 80,164 कोटि रूप्यकाणां प्रावधानं। 266 जनपदेषु जटिल सेवा चिकित्सालय खण्डानां 12 केन्द्रीय संस्थानानां स्थापना। भारत निर्मित निमोनियेति रोगरोधि सूच्यौषधस्य च देशवासिभ्यः प्रदानं वर्तन्ते। I have provided 35,000 crores of rupees
for COVID-19 vaccines in this year 21-22. I am committed to provide further funds if required. So the budget outlay for health and well-being is 2,23,846 crores in this BE 21-22 as against the BE of only 94,452 crores, and it marks an increase of 137%. अर्थसंकल्पपत्रे आधारभूत संरचनाः विशेषतोऽध्यताः सन्ति। वित्तमन्त्रिणा प्रोक्तं यत् एतत् पत्रं 6 स्तम्भाधारितं वर्तते। ते हि क्रमशः सन्ति स्वास्थ्य कल्याणं, भौतिक वित्तीयावसंरचना, आकांक्षी भारताय समावेशी विकासः, मानवाय नवजीवन संचारत्वं, नवाचारानुसन्धान विकासत्वं, न्यूनतम शासनाधिकतम शासनत्वं चेति। The budget proposals for 21-22 rest on 6 pillars: health and well-being, physical and financial capital and infrastructure, inclusive development for aspirational India, reinvigorating human capital, innovation and R&D, and a 6th, minimum government and maximum governance. प्रधानमंत्री नरेंद्र मोदी वित्त मंत्री पदारूढायै निर्मला सीतारमण वर्यायै तद्दलाय च वर्धापनानि प्रादात्। सः अकथयत् यत् अर्थसंकल्पपत्रमिदं जनानाम्, उद्योगानां, निवेशकानाम् आधारभूतस्वरूपाणां क्षेत्रेषु च सकारात्मकानि परिवर्तनानि विधास्यति। तेनोक्तं यत् ग्रामाः, कृषकाः च अस्य पत्रस्य केन्द्रबिन्दवः सन्ति। इमम् ऐतिहासिकं ख्यापयन् श्रीमोदी अवादीत् यत् आत्मनिर्भरतायाः दृष्टिकोणं द्रष्टुं शक्यते अस्मिन् पत्रे। अपि च स्वास्थ्यारोग्ययोः आधारितात् पत्रात् सर्वे अपि लाभान्विताः भविष्यन्ति। अस्मात् युवानाः वृत्तिता क्षेत्रे नवान् अवसरान् प्राप्स्यन्ति। श्रीमोदी अकथयत् यत् अस्मिन् अनेकानां परिवर्तनानां प्रावधानम् अस्ति, येन देशस्य विकासे, वृत्तिता सृजने च सहायता प्राप्स्यते। महिलानां जीवनं भद्रतरं, सुगमतरं च कर्तुम् अनेकानि प्रावधानानि विहितानि अत्र। तेन एतदपि उक्तं यत् अर्थसंकल्पपत्रे आधारभूतस्वरूपवत्सु सूक्ष्मेषु, लघुषु, मध्यमेषु च उद्योगेषु विशेषरूपेण ध्यानं केन्द्रितं कृतमस्ति। आज के बजट में आत्मनिर्भरता का विजन भी है और हर नागरिक, हर वर्ग का समावेश भी है। नियमों और प्रक्रियाओं को सरल बनाकर आम लोगों के जीवन में ईज ऑफ लिविंग को बढ़ाने पर इस बजट में जोर दिया गया है। ये बजट इंडिविजुअल्स, इन्वेस्टर्स, इंडस्ट्री और साथ ही इंफ्रास्ट्रक्चर सेक्टर में बहुत सकारात्मक बदलाव लाएगा। मैं इसके लिए देश की वित्त मंत्री निर्मला जी को और उनके साथी मंत्री अनुराग जी और उनकी टीम को बहुत बहुत बधाई देता हूं। सम्प्रति वार्तायाम् अल्पविरामः। भवन्तः डीडी न्यूज़ वाहिनीं पश्यन्तः तिष्ठन्तु। बढ़ो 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 मेरे संग, बढ़ो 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 मेरे संग, बढ़ो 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 बढ़ो। कुछ इसी तरह बच्चों के साथ साथ बढ़ते हैं LIC के चिल्ड्रंस प्लान्स, जो दे आकर्षक भुगतान बच्चों की हर बढ़ती अवस्था में। बढ़ो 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 मेरे संग। क्या शर्मा रहा है? दांत खाज खुजली है, हमें भी होती है। जालिम लोशन मुझे दादी ने दिया और बोली चर्म रोगों पर पड़े भारी। जालिम लोशन है पुराना खिलाड़ी, जो पुराना वही बेहतर है। जालिम लोशन, फास्टेस्ट, ट्रस्टेड, टेस्टेड TDO से। जालिम लोशन। उपराष्ट्रपतिः एम वेंकैया नायडू ह्यः नवदेहल्याम् आदिवासिनाम् आदिमहोत्सवस्य शुभारम्भं कृतवान्। अवसरेऽस्मिन् अनेके नेतारः अपि समुपस्थिताः आसन्।
अस्य आदिमहोत्सवस्य आयोजनं ट्राइफेड ट्राइब्स इंडिया इत्याभ्यां क्रियमाणम् अस्ति। अयं महोत्सवः 15 फरवरीतः प्रारप्स्यते। अस्मिन् महोत्सवे देशस्य प्रायः 1,000 शिल्पकाराः कलाकाराः च भागं गृह्णन्ति। अवसरेऽस्मिन् उपराष्ट्रपतिः एम वेंकैया नायडुः उक्तवान् यत् आदिवासिभिः अस्माकं परम्परा संस्कृतिनिधयः सुरक्षिताः सन्ति। अस्माभिश्च तद्वारा निर्मितोत्पादाः संवर्धयितव्याः, लोकप्रियाश्च विधातव्याः। प्रधानमन्त्री नरेन्द्र मोदी इस्राएल प्रधानमन्त्रिणा बेंजामिन नेतन्याहुना समं समभाषत। श्री मोदी जनवरी मासस्य 29 दिनाङ्के नवदिल्ल्याम् इस्राएलीय दूतावासस्य समीपं दुरापादितम् आततायि कृत्यं विनिन्दितवान्। प्रधानमन्त्रिणा नेतन्याहु समाश्वासितः यत् भारतम् इस्राएल राजनयिक परिसराणां सुरक्षाम् अभिलक्ष्य प्रतिबद्धम् अस्ति। तेन उक्तं यत् भारतं दोषिणाम् अन्वेषणाय दण्डनाय च सर्वविध संसाधनानि उपयुज्य यथाशक्ति प्रयतिष्यते। एतदतिरिच्य नेतृद्वयेन तत्तद्देशेषु कोविड-19 महामारीं विरुध्य अनुवर्तमानस्य संघर्षस्य प्रगतिविषये अपि परिचर्चितम्। म्यांमार देशे सैन्यबलेन सोमवासरे प्रशासन परिवर्तनं कृतम्। आंग सान सूचीं समेत्य नैके शीर्षनेतारः च निगृहीताः। एतेषां निग्रहणानन्तरं देशस्य सैन्यबलीय दृश्य श्रव्य प्रवाहिन्यां विज्ञापितं यत् साम्प्रतं तत्र आवर्षम् आपत्कालः प्रवर्तयिष्यते। म्यांमारे नवम्बर मासे सम्पन्नानां निर्वाचनानां परिणामम् अभिलक्ष्य विगतात् कतिपयकालात् प्रशासन सैन्यबलयोः मध्ये कलहः प्रवर्तते स्म। निर्वाचनेषु सूची इत्यस्याः नेशनल लीग फॉर डेमोक्रेसी पार्टी इति दलेन महता अन्तरालेन विजयः प्राप्तः। परञ्च सेनया मन्यते यत् निर्वाचनेषु छलः अभवत्। अपरतः अमेरिकया पुनरेकदा प्रतिबन्धाः प्रवर्तिताः। म्यांमारे शासन परिवर्तनं शीर्ष नेतॄणां निग्रहणं च अभिलक्ष्य भारतेन अतितरां चिन्ता प्रकाशिता अस्ति। भारतेन उक्तं यत् तत् सर्वदैव लोकतान्त्रिकरीत्या शासन हस्तान्तरणस्य पक्षे अवर्तत। सम्प्रति अनेन स्थितिः समीक्ष्यते। सन्दर्भेऽस्मिन् विदेश मन्त्रालयेन उक्तं यत् म्यांमार घटनाक्रमः नितरां चिन्ताक्रमः अस्ति। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।